श्रीभद्रलक्ष्मीस्तवम्। श्रीदेवी प्रथमं नाम, द्वितीयम् अमृतोद्भवा, तृतीयं कमला प्रोक्ता, चतुर्थं चन्द्रशोभना, पञ्चमं विष्णुपत्नी च, षष्ठं श्रीवैष्णवी तथा, सप्तमं तु वरारोहा, अष्टमं हरिवल्लभा, नवमं शारङ्गिनी प्रोक्ता, दशमं देवदेविका, एकादशं महालक्ष्मीः, द्वादशं लोकसुन्दरी। श्रीपद्मा कमला मुकुन्द महिषी लक्ष्मी त्रिलोकेश्वरी, मा क्षीराब्धिसुता विरिञ्चि जननी विद्यासरोजासना, सर्वाभीष्टफलप्रदेति सततं नामानि ये द्वादशं प्रातः शुद्धतरा पठन्त्यभीमतान् सर्वान् लभन्ते शुभान्। भद्रलक्ष्मीस्तवं नित्यं पुण्यमेतच्छुभावहम्। काले स्नात्वापि कावेर्यां जप श्रीवृक्षसन्निधौ। इति श्रीभद्रलक्ष्मीस्तवं सम्पूर्णम्।